अस्य श्रीललिताकवच स्तवरत्नमन्त्रस्य आनन्दभैरव ऋषिः अमृतविराट् छन्दः श्रीमहात्रिपुरसुन्दरी ललिता पराम्बा देवता। ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं श्रीललिताम्बा प्रसादसिद्ध्यर्थे श्रीललिताकवच स्तवरत्नमन्त्रजपे विनियोगः। ॐ ऐं अङ्गुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, श्रीं मध्यमाभ्यां नमः, श्रीमनामिकाभ्यां नमः, ह्रीं कनिष्ठिकाभ्यां नमः, ऐं करतलकरपृष्ठाभ्यां नमः, ह्रीं हृदयाय नमः, ऐं शिरसे स्वाहा, श्रीं शिखायै वौषट्, ऐं ह्रीं श्रीं कवचाय हुं, श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट्, ह्रीं ऐं श्रीमस्त्राय पट्, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थिता वागीशादिसमस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। ककारा पातु शीर्षं मे, एकारा पातु पालकम्, ईकारा चक्षुषि पातु श्रोत्रे रक्षेतलकारकः, ह्रीङ्कारा पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः, हकारा पातु कण्ठा मे सकारा स्कन्ददेशकम्, गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु, ह्रीङ्कारा पातु गुह्यकां कामकोटः सदा पातु कटिदेशं ममैव तु, सकारा पातु चोरु मे, ककारा पातु जानुनी, नकारा पातु जङ्घे मे, ह्रीङ्कारा पातु कुल्पगौ, शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा। मूलमन्त्रकृतं चैतत् कवचं यो पठेन्नरः प्रत्यकं नियतः प्रातः तस्य लोकावशं वदाः। इति श्री ब्रह्मदेवकृतं ललिता मूलमन्त्रकवचं सम्पूर्णम्। अस्य श्रीललिता कवच स्तवरत्नमन्त्रस्य आनन्दभैरव ऋषिः अमृतविराट् छन्दः श्रीमहात्रिपुरसुन्दरी ललिता पराम्बा देवता। ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं श्रीललिताम्बा प्रसादसिद्ध्यर्थे श्रीललिता कवच स्तवरत्नमन्त्रजपे विनियोगः। ॐ ऐं अङ्गुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, श्रीं मध्यमाभ्यां नमः, श्रीमनामिकाभ्यां नमः, ह्रीं कनिष्ठिकाभ्यां नमः, ऐं। करतलकरपृष्ठाभ्यां नमः। ह्रीं हृदयाय नमः। ऐं शिरसे स्वाहा। श्रीं शिखायै वौषट्। ऐं ह्रीं श्रीं कवचाय हुं। श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट्। ह्रीं ऐं श्रीमस्त्राय पट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थिता वागीशादिसमस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। ककारा पातु शीर्षं मे, एकारा पातु पालकम्, ईकारा चक्षुषि पातु श्रोत्रे रक्षेतलकारकः। ह्रीङ्कारा पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः। हकारा पातु कण्ठा मे सकारा स्कन्ददेशकम्। गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु। ह्रीङ्कारा पातु गुह्यकां कामकोटः सदा पातु कटिदेशं ममैव तु। सकारा पातु चोरु मे ककारा पातु जानुनी नकारा पातु जङ्घे मे ह्रीङ्कारा पातु कुल्पगौ। शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा। मूलमन्त्रकृतं चैतत् कवचं यो पठेन्नरः प्रत्यकं नियतः प्रातः तस्य लोकावशं वदाः। इति श्री ब्रह्मदेवकृतं ललिता मूलमन्त्रकवचं सम्पूर्णम्। अस्य श्री ललिता कवच स्तवरत्नमन्त्रस्य आनन्दभैरव ऋषिः अमृतविराट् छन्दः श्रीमहात्रिपुरसुन्दरी ललिता पराम्बा देवता। ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं श्रीललिताम्बा प्रसादसिद्ध्यर्थे श्रीललिता कवच स्तवरत्नमन्त्रजपे विनियोगः। ॐ ऐं अङ्गुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, श्रीं मध्यमाभ्यां नमः, श्रीमनामिकाभ्यां नमः, ह्रीं कनिष्ठिकाभ्यां नमः, ऐं करतलकरपृष्ठाभ्यां नमः, ह्रीं हृदयाय नमः, ऐं शिरसे स्वाहा, श्रीं शिखायै वौषट्, ऐं ह्रीं श्रीं कवचाय हुं, श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट्, ह्रीं ऐं श्रीमस्त्राय पट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थिता वागीशादिसमस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां। चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। ककारा पातु शीर्षं मे, एकारा पातु पालकम्, ईकारा चक्षुषि पातु श्रोत्रे रक्षेत लकारकः। ह्रीङ्कारा पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः। हकारा पातु कण्ठा मे सकारा स्कन्ददेशकम्। गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु। ह्रीङ्कारा पातु गुह्यकाम् कामकोटः सदा पातु कटिदेशं ममैव तु। सकारा पातु चोरु मे ककारा पातु जानुनी। नकारा पातु जङ्घे मे ह्रीङ्कारा पातु कुल्पगौ। शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा। मूलमन्त्रकृतं चैतत् कवचं यो पठेन्नरः प्रत्यकं नियतः प्रातः तस्य लोकावशं वदाः। इति श्री ब्रह्मदेवकृतं ललिता मूलमन्त्रकवचं सम्पूर्णम्। अस्य श्री ललिता कवच स्तवरत्नमन्त्रस्य आनन्दभैरव ऋषिः अमृतविराट् छन्दः श्रीमहात्रिपुरसुन्दरी ललिता पराम्बा देवता। ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं श्रीललिताम्बा प्रसादसिद्ध्यर्थे श्रीललिता कवच स्तवरत्नमन्त्रजपे विनियोगः। ॐ ऐं अङ्गुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, श्रीं मध्यमाभ्यां नमः, श्रीमनामिकाभ्यां नमः, ह्रीं कनिष्ठिकाभ्यां नमः, ऐं करतलकरपृष्ठाभ्यां नमः, ह्रीं हृदयाय नमः, ऐं शिरसे स्वाहा, श्रीं शिखायै वौषट्, ऐं ह्रीं श्रीं कवचाय हुं, श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट्, ह्रीं ऐं श्रीमस्त्राय पट्, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानं श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थिता वागीशादिसमस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। ककारा पातु शीर्षं मे, एकारा पातु पालकम्, ईकारा चक्षुषि पातु श्रोत्रे रक्षेत लकारकः। ह्रीङ्कारा पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः। हकारा पातु कण्ठा मे सकारा स्कन्ददेशकम्। गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु। ह्रीङ्कारा पातु गुह्यकाम् कामकोटः सदा पातु कटिदेशं ममैव तु। सकारा पातु चोरु मे। ककारा पातु जानुनी नकारा पातु जङ्घे मे ह्रीङ्कारा पातु कुल्पगौ शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा। मूलमन्त्रकृतं चैतत् कवचं यो पठेन्नरः प्रत्यकं नियतः प्रातः तस्य लोकावशं वदाः। इति श्री ब्रह्मदेवकृतं ललिता मूलमन्त्रकवचं सम्पूर्णम्। अस्य श्रीललिता कवच स्तवरत्नमन्त्रस्य आनन्दभैरव ऋषिः अमृतविराट् छन्दः श्रीमहात्रिपुरसुन्दरी ललिता पराम्बा देवता। ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं श्रीललिताम्बा प्रसादसिद्ध्यर्थे श्रीललिता कवच स्तवरत्नमन्त्रजपे विनियोगः। ॐ ऐं अङ्गुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, श्रीं मध्यमाभ्यां नमः, श्रीमनामिकाभ्यां नमः, ह्रीं कनिष्ठिकाभ्यां नमः, ऐं करतलकरपृष्ठाभ्यां नमः, ह्रीं हृदयाय नमः, ऐं शिरसे स्वाहा, श्रीं शिखायै वौषट्, ऐं ह्रीं श्रीं कवचाय हुं, श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट्, ह्रीं ऐं श्रीमस्त्राय पट्, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थिता वागीशादिसमस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मय कामकोटिनिलयां श्रीब्रह्मविद्यां भजे। ककारा पातु शीर्षं मे, एकारा पातु पालकम्, ईकारा चक्षुषि पातु श्रोत्रे रक्षेतलकारकः, ह्रीङ्कारा पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः, हकारा पातु कण्ठा मे सकारा स्कन्ददेशकं, गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु, ह्रीङ्कारा पातु गुह्यकां कामकोटः सदा पातु कटिदेशं ममैव तु, सकारा पातु चोरु मे, ककारा पातु जानुनी नकारा पातु जङ्घे मे, ह्रीङ्कारा पातु कुल्पगौ शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा। मूलमन्त्रकृतं चैतत् कवचं यो पठेन्नरः प्रत्यकं नियतः प्रातः तस्य लोकावशं वदाः। इति श्री ब्रह्मदेवकृतं ललिता मूलमन्त्रकवचं सम्पूर्णम्। अस्य श्रीललिता कवच स्तवरत्नमन्त्रस्य आनन्दभैरव ऋषिः अमृतविराट् छन्दः। श्रीमहात्रिपुरसुन्दरी ललिता पराम्बा देवता। ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं श्रीललिताम्बा प्रसादसिद्ध्यर्थे श्रीललिताकवच स्तवरत्नमन्त्रजपे विनियोगः। ॐ ऐं अङ्गुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, श्रीं मध्यमाभ्यां नमः, श्रीमनामिकाभ्यां नमः, ह्रीं कनिष्ठिकाभ्यां नमः, ऐं करतलकरपृष्ठाभ्यां नमः, ह्रीं हृदयाय नमः, ऐं शिरसे स्वाहा, श्रीं शिखायै वौषट्, ऐं ह्रीं श्रीं कवचाय हुं, श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट्, ह्रीं ऐं श्रीमस्त्राय पट्, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थिता वागीशादिसमस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। ककारा पातु शीर्षं मे, एकारा पातु पालकम्, ईकारा चक्षुषि पातु श्रोत्रे रक्षेतलकारकः, ह्रीङ्कारा पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः, हकारा पातु कण्ठा मे सकारा स्कन्ददेशकं, गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु, ह्रीङ्कारा पातु गुह्यकां कामकोटः सदा पातु कटिदेशं ममैव तु, सकारा पातु चोरु मे, ककारा पातु जानुनी, नकारा पातु जङ्घे मे, ह्रीङ्कारा पातु कुल्पगौ, शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा। मूलमन्त्रकृतं चैतत् कवचं यो पठे नरः प्रत्यकं नियतः प्रातः तस्य लोकावशं वदाः। इति श्री ब्रह्मदेवकृतं ललिता मूलमन्त्रकवचं सम्पूर्णम्। अस्य श्रीललिता कवच स्तवरत्नमन्त्रस्य आनन्दभैरवर्षिः अमृतविराट् छन्दः श्रीमहात्रिपुरसुन्दरी ललिता पराम्बा देवता। ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं श्रीललिताम्बा प्रसादसिद्ध्यर्थे श्रीललिताकवच स्तवरत्नमन्त्रजपे विनियोगः। ॐ ऐं अङ्गुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, श्रीं मध्यमाभ्यां नमः, श्रीमनामिकाभ्यां नमः, ह्रीं कनिष्ठिकाभ्यां नमः, ऐं करतलकरपृष्ठाभ्यां नमः, ह्रीं हृदयाय नमः, ऐं शिरसे स्वाहा। श्रीं शिखायै वौषट्। ऐं ह्रीं श्रीं कवचाय हुं। श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट्। ह्रीं ऐं श्रीमस्त्राय पट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थिता वागीशादिसमस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। ककारा पातु शीर्षं मे, एकारा पातु पालकम्, ईकारा चक्षुषि पातु श्रोत्रे रक्षेतलकारकः। ह्रीङ्कारा पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः। हकारा पातु कण्ठा मे सकारा स्कन्ददेशकम्। गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु। ह्रीङ्कारा पातु गुह्यकां कामकोटः सदा पातु कटिदेशं ममैव तु। सकारा पातु चोरु मे ककारा पातु जानुनी नकारा पातु जङ्घे मे ह्रीङ्कारा पातु कुल्पगौ। शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा। मूलमन्त्रकृतं चैतत् कवचं यो पठेन्नरः प्रत्यकं नियतः प्रातः तस्य लोकावशं वदाः। इति श्री ब्रह्मदेवकृतं ललिता मूलमन्त्रकवचं सम्पूर्णम्। अस्य श्री ललिता कवच स्तवरत्नमन्त्रस्य आनन्दभैरव ऋषिः अमृतविराट् छन्दः श्रीमहात्रिपुरसुन्दरी ललिता पराम्बा देवता। ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं श्रीललिताम्बा प्रसादसिद्ध्यर्थे श्रीललिता कवच स्तवरत्नमन्त्रजपे विनियोगः। ॐ ऐं अङ्गुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, श्रीं मध्यमाभ्यां नमः, श्रीमनामिकाभ्यां नमः, ह्रीं कनिष्ठिकाभ्यां नमः, ऐं करतलकरपृष्ठाभ्यां नमः, ह्रीं हृदयाय नमः, ऐं शिरसे स्वाहा, श्रीं शिखायै वौषट्, ऐं ह्रीं श्रीं कवचाय हुं, श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट्, ह्रीं ऐं श्रीमस्त्राय पट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थिता वागीशादिसमस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। ककारा पातु शीर्षं मे, एकारा पातु पालकम्, ईकारा चक्षुषि पातु श्रोत्रे रक्षेत लकारकः, ह्रीङ्कारा पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः, हकारा पातु कण्ठा मे सकारा स्कन्ददेशकम्, गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु, ह्रीङ्कारा पातु गुह्यकाम्, कामकोटः सदा पातु कटिदेशं ममैव तु, सकारा पातु चोरु मे, ककारा पातु जानुनी, नकारा पातु जङ्घे मे, ह्रीङ्कारा पातु कुल्पगौ, शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा। मूलमन्त्रकृतं चैतत् कवचं यो पठेन्नरः प्रत्यकं नियतः प्रातः तस्य लोकावशं वदाः। इति श्री ब्रह्मदेवकृतं ललिता मूलमन्त्रकवचं सम्पूर्णम्। अस्य श्री ललिता कवच स्तवरत्नमन्त्रस्य आनन्दभैरव ऋषिः, अमृतविराट् छन्दः, श्रीमहात्रिपुरसुन्दरी ललिता पराम्बा देवता, ऐं बीजं, ह्रीं शक्तिः, श्रीं कीलकं, श्रीललिताम्बा प्रसादसिद्ध्यर्थे श्रीललिता कवच स्तवरत्नमन्त्रजपे विनियोगः। ॐ ऐं अङ्गुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, श्रीं मध्यमाभ्यां नमः, श्रीमनामिकाभ्यां नमः, ह्रीं कनिष्ठिकाभ्यां नमः, ऐं करतलकरपृष्ठाभ्यां नमः, ह्रीं हृदयाय नमः, ऐं शिरसे स्वाहा, श्रीं शिखायै वौषट्, ऐं ह्रीं श्रीं कवचाय हुं, श्रीं ह्रीं ऐं नेत्रत्रयाय वौषट्, ह्रीं ऐं श्रीमस्त्राय पट, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थिता वागीशादिसमस्तभूतजननीं हंसे शिवकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। ककारा पातु शीर्षं मे, एकारा पातु पालकम्, ईकारा चक्षुषि पातु श्रोत्रे रक्षेत लकारकः, ह्रीङ्कारा पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः, हकारा पातु कण्ठा मे सकारा स्कन्ददेशकम्, गकारो हृदयं पातु हकारो जठरं तथा नकारो नाभिदेशन्तु, ह्रीङ्कारा पातु गुह्यकाम्, कामकोटः सदा पातु कटिदेशं ममैव तु, सकारा पातु चोरु मे, ककारा पातु जानुनी, नकारा पातु जङ्घे मे, ह्रीङ्कारा पातु कुल्पगौ शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा। मूलमन्त्रकृतं चैतत् कवचं यो पठेन्नरः प्रत्यकं नियतः प्रातः तस्य लोकावशं वदाः। इति श्रीब्रह्मदेवकृतं ललिता मूलमन्त्रकवचं सम्पूर्णम्। घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ। घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्। ॐ घनाम्बिकायै विद्महे महातपायै धीमहि तन्नो ललिता प्रचोदयात्। ॐ त्रिपुरसुन्दरी विद्महे कामेश्वर्यै च धीमहि तन्नो क्लिन्ने प्रचोदयात्।